सर्वेभ्यः नमो नमः। चतुरः वृद्धः। कस्मिन् ग्रामे कश्चन वृद्धः वनमार्गतः गतवान्। यदा सः मार्गे श्रान्तः जातः तदा एकस्य वृक्षस्य अधः छायायाम् उपविष्टवान्। तस्मिन् वृक्षे बहूनि फलानि, बहवः वानराः च आसन्। सः यद्यपि वृक्षम् आरुह्य फलानि स्वीकर्तुं समर्थः, तथापि वानरेभ्यः भयतः आरोहणं न कृतवान्। अतः सः तानि फलानि स्वीकर्तुम् उपायं चिन्तितवान्। वृद्धः यत्र उपविष्टवान् तत्र शिलाखण्डाः आसन्। वृद्धः चिन्तितवान्, यदि अहं शिलाखण्डेन वानरान् ताडयामि तर्हि वानराः अपि फलैः मां ताडिष्यन्ति। ततः शिलाखण्डेन वानरान् ताडितवान्। यथा वृद्धः वानरान् ताडितवान् तथा एव क्रुद्धः वानराः अपि वृक्षस्य फलैः वृद्धं ताडितवन्तः। तानि फलानि स्वीकृत्य वृद्धः सन्तोषेण गतवान्। चातुर्यवरिष्ठ समाधोनोपकरणम्।